द्वितीयोऽध्यायः प्रथमः खण्डः ओमित्येतदक्षरम् इत्यादिना सामावयवविषयमुपासनमनेकफलमुपदिष्टम्। अनन्तरं च स्तोभाक्षरविषयमुपासनमुक्तम्। सर्वथापि सामैकदेशसम्बद्धमेव तदिति। अथेदानीं समस्ते साम्नि समस्तसामविषयाण्युपासनानि वक्ष्यामीत्यारभते श्रुतिः। युक्तं हि एकदेशोपासनानन्तरमेकदेशिविषयमुपासनमुच्यत इति। समस्तस्य खलु साम्ना उपासना साधु यत्खलु साधु तत्सामेत्याचक्षते यदसाधु तदसामेति। समस्तस्य सर्वावयवविशिष्टस्य पाञ्चभक्तिकस्य साप्तभक्तिकस्य च इत्यर्थः। खल्विति वाक्यालङ्कारार्थः। साम्ना उपासनं साधु। समस्ते साम्नि साधुदृष्टिविधिपरत्वान्न पूर्वोपासननिन्दार्थत्वं साधुशब्दस्य। ननु पूर्वत्राविद्यमानं साधुत्वं समस्ते साम्यभिधीयते। न साधु सामेत्युपास्ते इत्युपसंहारात्। साधुशब्दः शोभनवाची। कथमवगम्यत इति। आह यत्खलु लोके साधु शोभनमनवद्यं प्रसिद्धम्। तत्सामेत्याचक्षते कुशलाः। यदसाधु विपरीतं तदसामेति। तदुताप्याहुः साम्नैनमुपागादिति साधुनैनमुपागादित्येव तदाहुरसाम्नैनमुपागादित्यसाधुनैनमुपागादित्येव तदाहुः। तत्तत्रैव साध्वसाधुविवेककरणे उताप्याहुः। साम्ना एनं राजानं सामन्तं च उपागातुपगतवान्। कोऽसौ यतः असाधुत्वप्राप्त्याशङ्का सा इत्यभिप्रायः। शोभनाभिप्रायेण साधुना एनमुपागातीत्येव तत्र आहुः लौकिकाः बन्धनाद्साधुकारमपश्यन्तः। यत्र पुनर्विपर्ययेण बन्धनाद्यसाधुकार्यं पश्यन्ति तत्र असाम्ना एनमुपागादिति असाधुनैनमुपागादित्येव तदाहुः। अथोताप्याहुः साम नो बतेति यत्साधु भवति साधु बतेत्येव तदाहुरसाम नो बतेति यदसाधु भवत्यसाधु बतेत्येव तदाहुः। अथोताप्याहुः स्वसंवेद्यं साम नः अस्माकं बतेति अनुकम्पयन्तः संवृत्तमित्याहुः। एतत्तैरुक्तं भवति। यत्साधु भवति साधु बतेत्येव तदाहुः। विपर्यये जाते असाम नो बतेति। यदसाधु भवति असाधु बतेत्येव तदाहुः। तस्मात् सामसाधुशब्दयोरेकार्थत्वं सिद्धम्। स य एतदेवं विद्वान् साधु सामेत्युपास्तेभ्याशो ह यदेन साधवो धर्मा च गच्छेयुरुप च नमेयुः। अतः स यः कश्चित् साधु सामेति साधुगुणवत्सामेत्युपास्ते समस्तं साम साधुगुणवद्विद्वान्। तस्यैतत्फलम् अभ्यासो हा क्षिप्रं हा। यतीति क्रियाविशेषणार्थम्। एनम् उपासकं साधवः शोभनाः धर्माः श्रुतिस्मृत्यविरुद्धाः च गच्छेयुः आगच्छेयुश्च। न केवलमागच्छेयुः उप च नमेयुः उपनमेयुश्च।
भोग्यत्वेनोपतिष्ठेयुरित्यर्थः। इति प्रथमखण्डभाष्यम्। द्वितीयः खण्डः लोकेषु पञ्चविधः सामोपासिता पृथिवी हीङ्कारः अग्निः प्रस्तावोऽन्तरिक्षमुद्गीथ आदित्यः प्रतिहारो द्यौर्निधनमित्यूर्ध्वेषु तानि पुनस्तानि साधुदृष्टिविशिष्टानि समस्तानि सामान्युपासानीति। इमानि तान्युच्यन्ते लोकेषु पञ्चविधम् इत्यादीनि। ननु लोकादिदृष्ट्या तान्युपास्यानि साधुदृष्ट्या च इति विरुद्धम्। न साध्वर्थस्य लोकादिकार्येषु कारणस्यानुगतत्वात् मृदादिवद्धटादिविकारेषु साधुशब्दवाच्योऽर्थो धर्मो ब्रह्म वा सर्वथापि लोकादिकारेष्वनुगतम्। अतः यथा यत्र घटादिदृष्टिः मृदादिदृष्ट्यनुगतैव सा तथा साधुदृष्ट्यनुगतैव लोकादिदृष्टिः धर्मादिकार्यत्वालोकादीनाम्। यद्यपि कारणत्वमविशिष्टं ब्रह्मधर्मयोः तथापि धर्म एव साधुशब्दवाच्या इति युक्तम्। साधुकारी साधुर्भवति इति धर्मविषये साधुशब्दप्रयोगात्। ननु लोकादिकार्येषु कारणस्यानुगतत्वादर्थप्राप्तैव तद्दृष्टिरिति साधु सामेत्युपास्ते इति न वक्तव्यम्। न शास्त्रगम्यत्वात्तद्दृष्टेः सर्वत्र हि शास्त्रप्रापिता एव धर्म उपास्याः न विद्यमाना अप्यशास्त्रीयाः। लोकेषु पृथिव्यादिषु पञ्चविधं पञ्चभक्तिभेदेन पञ्चप्रकारं साधु समस्तं सामोपासिता। कथं पृथिवी हीङ्कारः लोकेष्विति या सप्तमी तां प्रथमात्वेन विपरिणमय्य पृथिवीदृष्ट्या हीङ्कारे पृथिवी हीङ्कारा इत्युपासिता। व्यत्यस्य वा सप्तमी श्रुतिं लोकविषयां हीङ्कारादिषु पृथिव्यादिदृष्टिं कृत्वोपासिता। तत्र पृथिवी हीङ्कारः प्राथम्यसामान्यात् अग्निः प्रस्तावः अग्नौ हि कर्माणि प्रस्तूयन्ते प्रस्तावश्च भक्तिः अन्तरिक्षमुद्गीथः अन्तरिक्षं हि गगनं गकारविशिष्टश्चोद्गीथः आदित्यः प्रतिहारः प्रतिप्राण्यभिमुखत्वान्मां प्रति मां प्रतीति द्यौर्निधनम् दिवि निधीयन्ते हि इतो गता इत्यूर्ध्वेषूर्ध्वगतेषु लोकदृष्ट्या सामोपासनम्। अथावृत्तेषु द्यौर्हीङ्कार आदित्यः प्रस्तावोऽन्तरिक्षमुद्गीथोऽग्निः प्रतिहारः पृथिवी निधनम्। अथ आवृत्तेषु अवाङ्मुखेषु पञ्चविधमुच्यते सामोपासनम्। गत्यागतिविशिष्टा हि लोकाः यथा ते तथा दृष्ट्यैव सामोपासनं विधीयते यतः। अत आवृत्तेषु लोकेषु द्यौर्हीङ्कारः प्राथम्यात् आदित्यः प्रस्तावः उदिते ह्यादित्ये प्रस्तूयन्ते कर्माणि प्राणिनाम्। अन्तरिक्षमुद्गीथः पूर्ववत् अग्निः प्रतिहारः प्राणिभिः प्रतिहरणादग्नेः पृथिवी निधनम्। तत आगतानामिह निधनात् कल्पन्ते हास्मै लोका ऊर्ध्वाश्चावृत्ताश्च य एतदेवं विद्वान् लोकेषु पञ्चविधं सामोपास्ते।
उपासनफलं कल्पन्ते समर्था भवन्ति ह अस्मै लोका ऊर्ध्वाश्च आवृत्ताश्च गत्यागतिविशिष्टा भोग्यत्वेन व्यवतिष्ठन्त इत्यर्थः। य एतदेवं विद्वान् लोकेषु पञ्चविधं समस्तं साधु सामेत्युपास्ते इति सर्वत्र योजना पञ्चविध्ये सप्तविध्ये च इति द्वितीयखण्डभाष्यम्। तृतीयः खण्डः वृष्टौ पञ्चविधं सामोपासित पुरोवातो हिंकारो मेघो जायते स प्रस्तावो वर्षति स उद्गीथो विद्योतते स्तनयति स प्रतिहार उद्गृह्णाति तन्निधनम्। वृष्टौ पञ्चविधं साम उपासिता लोकस्थितेः वृष्टिनिमित्तत्वादानन्तरं पुरोवातो हिंकारः पुरोवाताद्युद्ग्रहणान्ता हि वृष्टिः यथा सामा हिंकारादिनिधनान्तम् अतः पुरोवातो हिंकारः प्राथम्यात्। मेघो जायते स प्रस्तावः प्रावृषि मेघजनने वृष्टेः प्रस्ताव इति हि प्रसिद्धिः। वर्षति स उद्गीथः श्रैष्ठ्यात् विद्योतते स्तनयति स प्रतिहारः प्रतिहृतत्वात् उद्गृह्णाति तत्निधनम् समाप्तिसामान्यात्। वर्षति हास्मै वर्षयति हाय एतदेवं विद्वान् वृष्टौ पञ्चविधं सामोपास्ते फलमुपासनस्य वर्षति ह अस्मै इच्छातः तथा वर्षयति ह असत्यामपि वृष्टौ य एतदित्यादि पूर्ववत् इति तृतीयखण्डभाष्यम्। चतुर्थः खण्डः सर्वास्वप्सु पञ्चविध सामोपासित मेघो यत्सम्प्लवते स हिंकारो यद्वर्षति स प्रस्तावो याः प्राच्यः स्यन्दन्ते स उद्गीथो याः प्रतीच्यः स प्रतिहारः समुद्रो निधनम्। सर्वास्वप्सु पञ्चविधं साम उपासिता वृष्टिपूर्वकत्वात् सर्वासामपामानन्तर्यम् मेघो यत्सम्प्लवते एकीभावेनेतरेतरं घनीभवति मेघः यदा उन्नतः तदा सम्प्लवते इत्युच्यते। तदा अपामारब्धः स हिंकारः यद्वर्षति स प्रस्तावः आपः सर्वतो व्याप्तुं प्रस्तुताः याः प्राच्यः स्यन्दन्ते स उद्गीथः श्रौष्ठ्यात् याः प्रतीच्यः स प्रतिहारः प्रतिशब्दसामान्यात् समुद्रो निधनम् तन्निधनत्वादपाम्। न हाप्सु पेताप्सुमान् भवति य एतदेवं विद्वान् सर्वास्वप्सु पञ्चविध सामोपास्ते न ह अप्सु प्रैतिं नेच्छति चेत् अप्सुमान् अम्मान् भवति फलम् इति चतुर्थखण्डभाष्यम्। पञ्चमः खण्डः ऋतुषु पञ्चविध सामोपासित वसन्तो हिंकारो ग्रीष्मः प्रस्तावो वर्ष उद्गीथः शरत्प्रतिहारो हेमन्तो निधनम्। ऋतुषु पञ्चविधं साम उपासिता ऋतुव्यवस्थाया यथोक्ताम्बुनिमित्तत्वादानन्तर्यम् वसन्तो हिंकारः प्राथम्यात् ग्रीष्मः प्रस्तावः यवादिसंग्रहः प्रस्तूयते हि प्रावृडर्थम् वर्ष उद्गीथः प्राधान्यात् शरत् प्रतिहारः रोगिणां मृतानां च प्रतिहरणात्
हेमन्तो निधनम् निवाते निधनात् प्राणिनाम् कल्पन्ते हास्मा या एतदेवं विद्वान् ऋतुषु पञ्चविध सामोपास्ते फलं कल्पन्ते ह ऋतुव्यवस्थानुरूपं भोग्यत्वेनास्मै उपासकाय ऋतवः ऋतुमानार्तवैर्भोगैश्च सम्पन्नो भवतीत्यर्थः इति पञ्चमखण्डभाष्यम् षष्ठः खण्डः पशुषु पञ्चविध सामोपासिता जाहिंकारोवयः प्रस्तावो गाव उद्गीथोऽश्वाः प्रतिहारः पुरुषो निधनम् पशुषु पञ्चविधं साम उपासिता सम्यग् वृत्तेष्वृतुषु पशव्यः काल इत्यानन्तरम् अजाहिंकारः प्राधान्यात् प्राथम्याद्वा अजः पशूनां प्रथमः इति श्रुतेः अवयः प्रस्तावः साहचर्यदर्शनादजावीनां गाव उद्गीथः श्रैष्ठ्यात् अश्वाः प्रतिहारः प्रतिहारणात् पुरुषाणां पुरुषो निधनम् पुरुषाश्रयत्वात् पशूनाम् भवन्ति हास्य पशवः पशुमान् भवति य एतदेवं विद्वान् पशुषु पञ्चविध सामोपास्ते फलं भवन्ति अस्य पशवः पशुमान् भवति पशुफलैश्च भोगत्यागादिभिर्युज्यत इत्यर्थः इति षष्ठखण्डभाष्यम् सप्तमः खण्डः प्राणेषु पञ्चविधं परोवरीयः सामोपासिता प्राणो हिंकारो वाक्प्रस्तावश्चक्षुरुद्गीथः श्रोत्रं प्रतिहारो मनो निधनं परोवरीयांसि वा एतानि प्राणेषु पञ्चविधं परोवरीयः साम उपासिता परं परं वरीयस्त्वगुणवत् प्राणदृष्टिविशिष्टं सामोपासितेत्यर्थः प्राणो हिंकारः उत्तरोत्तरवरीयसां प्राथम्यात् वाक् प्रस्तावः वाचा हि प्रस्तूयते सर्वम् वाग्वरीयसी प्राणात् अप्राप्तमप्युच्यते वाचा प्राप्तस्यैव तु गन्धस्य ग्राहकः प्राणः चक्षुरुद्गीथः वाचो बहुतरविषयं प्रकाशयति चक्षुः अतो वरीयो वाचः उद्गीथः श्रैष्ठ्यात् श्रोत्रं प्रतिहारः प्रतिहृतत्वात् वरीयश्चक्षुषः सर्वतः श्रवणात् मनो निधनम् मनसि हि निधीयन्ते पुरुषस्य भोग्यत्वेन सर्वेन्द्रियाहृता विषयाः वरीयस्त्वं च श्रोत्रान्मनसः सर्वेन्द्रियविषयव्यापकत्वात् अतीन्द्रियविषयोऽपि मनसो गोचरा एवेति यथोक्तहेतुभ्यः परोवरीयांसि प्राणादीनि वै एतानि परोवरीयो हास्य भवति परोवरीयसो ह लोकाञ्जयति य एतदेवं विद्वान् प्राणेषु पञ्चविधं परोवरीयः सामोपास्त इति तु पञ्चविधस्य एतद्दृष्ट्या विशिष्टं यः परोवरीयः साम उपास्ते परोवरीयो ह अस्य जीवनं भवतीत्युक्तार्थम् इति तु पञ्चविधस्य साम्न उपासनमुक्तमिति सप्तविधे वक्ष्यमाणविषये बुद्धिसमाधानार्थम् निरपेक्षो हि पञ्चविधे वक्ष्यमाणे बुद्धिं समाधित्सति इति सप्तमखण्डभाष्यम्
अष्टमः खण्डः अथ सप्तविधस्य वाचि सप्तविधः सामोपासिता यत्किञ्च वाचोऽहमिति स हिंकारो युत्प्रेति स प्रस्तावो यदेति स आदिः। अथ अनन्तरं सप्तविधस्य समस्तस्य साम्ना उपासनं साध्विदमारभ्यते। वाचि इति सप्तमी पूर्ववत् वाग्दृष्टिविशिष्टं सप्तविधं सामोपासितेत्यर्थः। यत्किञ्च वाचः शब्दस्य हुमिति यो विशेषः स हिंकारः। हकारसामान्यात् यत्प्रेति शब्दरूपं स प्रस्तावः। सामान्यात् यता इति स आदिः। आकारसामान्यात् आदिरित्योङ्कारः। सर्वादित्वात् यदुदिति स उद्गीतो यत्प्रतीति स प्रतिहारो यदुपेति स उपद्रवो यन्नीति तन्निधनम्। यदुदिति स उद्गीतः उत्पूर्वत्वादुद्गीतस्य। यत्प्रतीति स प्रतिहारः। प्रतिसामान्यात् यदुपेति स उपद्रवः उपोपक्रमत्वादुपद्रवस्य। यन्नीति तन्निधनम्। नि शब्दसामान्यात् दुग्धेऽस्मै वाग्दोहं यो वाचो दोहोन्नवानन्नादो भवति य एतदेवं विद्वान् वाचि सप्तविधः सामोपास्ते। दुग्धेऽस्मै इत्याद्युक्तार्थम् इति अष्टमखण्डभाष्यम्। नवमः खण्डः अथ खल्वमुमादित्य सप्तविधः सामोपासिता सर्वदा समस्तेन साम मां प्रतीति सर्वेण समस्तेन सामा। अवयवमात्रे साम्यादित्यदृष्टिः पञ्चविधेषुक्ता प्रथमे चाध्याये। अथ इदानीं खलु अमुमादित्यं समस्ते साम्यवयवविभागशोध्यस्य सप्तविधं सामोपासिता। कथं पुनः सामत्वमादित्यस्येति उच्यते। उद्गीतत्वे हेतुवदादित्यस्य सामत्वे हेतुः। कोऽसौ सर्वदा समः वृद्धिक्षयाभावात् तेन हेतुना साम आदित्यः मां प्रतीति तुल्यां बुद्धिमुत्पादयति। अतः सर्वेण समः। अतः साम समत्वादित्यर्थः। उद्गीतभक्तिसामान्यवचनादेव लोकादिषुक्तसामान्यात् हिंकारादित्वं गम्यत इति हिंकारादित्वे कारणं नोक्तम्। सामत्वे पुनः सवितुरनुक्तं कारणं न सुबोधमिति समत्वमुक्तम्। तस्मिन्निमानि सर्वाणि भूतान्यन्वायत्तानीति विद्यात् तस्य यत्पुरोदयात् स हिंकारस्तदस्य पशवोऽन्वायत्तास्तस्मात् ते हिं कुर्वन्ति हिंकारभाजिनो ह्येतस्य साम्नः। तस्मिन्नादित्ये अवयवविभागशः इमानि वक्ष्यमाणानि सर्वाणि भूतानि अन्वायत्तानि अनुगतान्यादित्यमुपजीव्यत्वेन इति विद्यात्। कथं तस्य आदित्यस्य यत्पुरोदयात् धर्मरूपं स हिंकारः भक्तिः। तत्रेदं सामान्यम् यत्तस्य हिंकारभक्तिरूपम्। तदस्यादित्यस्य साम्नः पशवः गवादयः अन्वायत्ताः अनुगताः तद्भक्तिरूपमुपजीवन्तीत्यर्थः। यस्मादेवं
तस्मात् ते हिं कुर्वन्ति पशवः प्रागुदयात्। तस्माद्धिङ्कारभाजिनो हि एतस्य आदित्याख्यस्य साम्नः तद्भक्तिभजनशीलत्वाद्धि त एवं वर्तन्ते। अथ यत्प्रथमोदिते स प्रस्तावस्तदस्य मनुष्या अन्वायत्तास्तस्मात् ते प्रस्तुतिकामाः प्रशंसाकामाः प्रस्तावभाजिनो ह्येतस्य साम्नः। अथ यत्प्रथमोदिते सवितृरूपम् तदस्य आदित्याख्यस्य साम्नः स प्रस्तावः तदस्य मनुष्या अन्वायत्ताः पूर्ववत्। तस्मात् ते प्रस्तुतिं प्रशंसां कामयन्ते। यस्मात् प्रस्तावभाजिनो हि एतस्य साम्नः। अथ यत्संगववेलाया स आदिस्तदस्य वयांस्यन्वायत्तानि तस्मात्तान्यन्तरिक्षेनारम्भणान्यादायात्मानं परिपतन्त्यादिभाजिनी ह्येतस्य साम्नः। अथ यत्संगववेलायां गवां रश्मीनां संगमनं संगवो यस्यां वेलायाम् गवां वा वत्सैः सहः स संगववेला तस्मिन् काले यत्सावित्रं रूपम् स आदिः भक्तिविशेषः ओङ्कारः। तदस्य वयांसि पक्षिणोऽन्वायत्तानि यत एवं तस्मात् तानि वयांसि अन्तरिक्षे अनारम्भणानि अनालम्बनानि आत्मानमादाय आत्मानमेव आलम्बनत्वेन गृहीत्वा परिपतन्ति गच्छन्ति। अत आकारसामान्यादादिभक्तिभाजिनी हि एतस्य साम्नः। अथ यत्सम्प्रतिमध्यन्दिने स उद्गीतस्तदस्य देवा अन्वायत्तास्तस्मात् ते सत्तमाः प्राजापत्यानामुद्गीतभाजिनो ह्येतस्य साम्नः। अथ यत्सम्प्रतिमध्यन्दिने ऋजुमध्यन्दिने इत्यर्थः। स उद्गीतभक्तिः तदस्य देवा अन्वायत्ताः द्योतनातिशयात् तत्काले। तस्मात् ते सत्तमाः विशिष्टतमाः प्राजापत्यानां प्रजापत्यपत्यानाम् उद्गीतभाजिनो हि एतस्य साम्नः। अथ यदूर्ध्वं मध्यन्दिनात् प्रागपराह्णात् स प्रतिहारस्तदस्य गर्भः अन्वायत्तास्तस्मात् ते प्रतिहृतानावपद्यन्ते प्रतिहारभाजिनो ह्येतस्य साम्नः। अथ यदूर्ध्वं मध्यन्दिनात् प्रागपराह्णात् यद्रूपं सवितुः स प्रतिहारः तदस्य गर्भः अन्वायत्ताः। अतः ते सवितुः प्रतिहारभक्तिरूपेणोर्ध्वं प्रतिहृताः सन्तः नावपद्यन्ते नाधः पतन्ति तद्द्वारे सत्यपीत्यर्थः। यतः प्रतिहारभाजिनो हि एतस्य साम्नो गर्भाः। अथ यदूर्ध्वमपराह्णात् प्रागस्तमयात् सुपद्रवस्तदस्यारण्या अन्वायत्तास्तस्मात् ते पुरुषं दृष्ट्वा कक्षाश्वभ्रमित्युपद्रवन्त्युपद्रवभाजिनो ह्येतस्य साम्नः। अथ यदूर्ध्वमपराह्णात् प्रागस्तमयात् स उपद्रवः तदस्य आरण्याः पशवः अन्वायत्ताः। तस्मात् ते पुरुषं दृष्ट्वा भीताः कक्षम् अरण्यं श्वभ्रं भयशून्यमिति उपद्रवन्ति उपगच्छन्ति।
दृष्ट्वोपद्रवणातोपद्रवभाजिनो हि एतस्य साम्नः। अथ यत्प्रथमास्तमिते तन्निधनं तदस्य पितरोऽन्वा यत्तास्तस्मात् तानि दद्धति निधनभाजिनो ह्येतस्य साम्ना एवं खल्वमुमादित्यं सप्तविधः सामोपास्ते। अथ यत्प्रथमास्तमिते दर्शनं जिगमिषति सवितरि तन्निधनं तदस्य पितरः अन्वायत्ताः तस्मात् तानि दधति पितृपितामहप्रपितामहरूपेण दर्भेषु निक्षिपन्ति तान् तदर्थं पिण्डान्वा स्थापयन्ति। निधनसम्बन्धान्निधनभाजिनो हि एतस्य साम्नः पितरः। एवमवयवशः सप्तधा विभक्तं खलु अमुमादित्यं सप्तविधं सामोपास्ते यः तस्य तदापत्तिः फलमिति वाक्यशेषः। इति नवमखण्डभाष्यम्। दशमः खण्डः मृत्युः आदित्यः अहोरात्रादिकालेन जगतः प्रमापयितृत्वात् तस्य अतितरणाय इदं सामोपासनमुपदिश्यते। अथ खल्वात्मसम्मितमतिमृत्यु सप्तविधः सामोपासिता हिंकार इति त्राक्षरं प्रस्ताव इति त्राक्षरं तत्समम्। अथ खलु अनन्तरम् आदित्यमृत्युविषयसामोपासनस्य आत्मसम्मितं स्वावयवतुल्यतया मितं परमात्मतुल्यतया वा सम्मितम् अतिमृत्यु मृत्युजयहेतुत्वात् यथा प्रथमेऽध्याये उद्गीतभक्तिनामाक्षराणि उद्गीत इत्युपास्यत्वेनोक्तानि तथेह साम्नः सप्तविधभक्तिनामाक्षराणि समाहृत्य त्रिभिस्त्रिभिः समतया सामत्वं परिकल्प्य उपास्यत्वेन उच्यन्ते। तदुपासनं मृत्युगोचराक्षरसंख्यासामान्येन मृत्युं प्राप्य तदतिरिक्ताक्षरेण तस्य आदित्यस्य मृत्योरतिक्तमनायैव संक्रमणं कल्पयति। अतिमृत्यु सप्तविधं साम उपासिता मृत्युमतिक्रान्तमतिरिक्ताक्षरसंख्यया इत्यतिमृत्यु साम। तस्य प्रथमभक्तिनामाक्षराणि हिंकार इति। एतत् त्राक्षरं भक्तिनाम प्रस्ताव इति च भक्तेस्त्राक्षरमेव नाम। तत्पूर्वेण समम् आदिरिति द्वाक्षरं प्रतिहार इति चतुरक्षरं तत इहैकं तत्समम्। आदिरिति द्वाक्षरम् सप्तविधस्य साम्नः संख्यापूरणे ओङ्कारः आदिरित्युच्यते। प्रतिहार इति चतुरक्षरम् तत इहैकमक्षरमवच्छिद्य आद्यक्षरयोः प्रक्षिप्यते। तेन तत् सममेव भवति। उद्गीत इति त्राक्षरमुपद्रव इति चतुरक्षरं त्रिभिस्त्रिभिः समं भवत्यक्षरमतिशिष्यते त्राक्षरं तत्समम्। उद्गीत इति त्राक्षरम् उपद्रव इति चतुरक्षरं त्रिभिस्त्रिभिः समं भवति। अक्षरमतिशिष्यते अतिरिच्यते। तेन वैषण्ये प्राप्ते साम्नः समत्वकरणाय आह तदेकमपि सदक्षरमिति त्राक्षरमेव भवति। अतः तत्समम् निधनमिति त्राक्षरं तत्सममेव भवति। तानि ह वा एतानि द्वाविंशतिरक्षराणि। निधनमिति त्राक्षरं तत्सममेव भवति।
एवं त्राक्षरसमतया सामत्वं सम्पाद्य यथा प्राप्तान्येवाक्षराणि सङ्ख्यायन्ते तानि हा वा एतानि सप्तभक्तिनामाक्षराणि द्वाविंशतिः। एकविंशत्यादित्यमाप्नोत्येकविंशो वा इतोऽसावादित्यो द्वाविंशेन परमादित्याज्जयति तन्नाकं तद्विशोकम्। तत्र एकविंशत्यक्षरसङ्ख्यया आदित्यमाप्नोति मृत्युम्। यस्मादेकविंशः इतः अस्माल्लोकात् असावादित्यः सङ्ख्यया 12 मासाः पञ्चर्तवस्त्रय इमे लोका असावादित्य एकविंशः इति श्रुतेः। अतिशिष्टेन द्वाविंशेनाक्षरेण परं मृत्योः आदित्यात् जयति आप्नोतीत्यर्थः। यच्च तदादित्यात् परं किं तत् न कम् कमिति सुखं तस्य प्रतिषेधोऽकं तन्न भवतीति न कम् कमेवेत्यर्थः। मृत्युविषयत्वाद्दुःखस्य विशोकं च तद्विगतशोकं मानसदुःखरहितमित्यर्थः। तदाप्नोतीति। आप्नोति हादित्यस्य जयं परो हास्यादित्यजयाज्जयो भवति य एतदेवं विद्वानात्मसम्मितमतिमृत्यु सप्तविधा सामोपास्ते सामोपास्ते। उक्तस्यैव पिण्डितार्थमाह एकविंशतिसङ्ख्यया आदित्यस्य जयमनु परो ह। अस्य एवंविधः आदित्यजयात् मृत्युगोचरात् परो जयो भवति द्वाविंशत्यक्षरसङ्ख्ययेत्यर्थः। य एतदेवं विद्वानित्याद्युक्तार्थम् तस्यैतद्यथोक्तं फलमिति। द्विरभ्यासः साप्तविध्यसमाप्त्यर्थः इति दशमखण्डभाष्यम्। 11 खण्डः मनोऽहिंकारो वाक्प्रस्तावश्चक्षुरुद्गीतः श्रोत्रं प्रतिहारः प्राणो निधनमेतद्गायत्रं प्राणेषु प्रोतम्। विना नामग्रहणं पञ्चविधस्य सप्तविधस्य च साम्न उपासनमुक्तम्। अथेदानीं गायत्रादिनामग्रहणपूर्वकं विशिष्टफलानि सामोपासनान्तराण्युच्यन्ते। यथाक्रमं गायत्रादीनां कर्मणि प्रयोगः तथैव मनोऽहिंकारः मनसः सर्वकरणवृत्तीनां प्राथम्यात्। तदनन्तर्यात् वाक्प्रस्तावः चक्षुः उद्गीतः श्रैष्ठ्यात् श्रोत्रं प्रतिहारः प्रतिहृतत्वात् प्राणो निधनम्। यथोक्तानां प्राणे निधनात् स्वापकाले एतद्गायत्रं साम प्राणेषु प्रोतम्। गायत्र्याः प्राणसंस्तुतत्वात् स एवमेतद्गायत्रं प्राणेषु प्रोतं वेद प्राणी भवति सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्या महामनाः स्यात् तद्व्रतम्। सः य एवमेतद्गायत्रं प्राणेषु प्रोतं वेद प्राणी भवति अविकलकरणो भवतीत्येतत्। सर्वमायुरेति 100 वर्षाणि सर्वमायुः पुरुषस्य इति श्रुतेः। ज्योकुज्ज्वलः सन् जीवति महान् भवति प्रजादिभिः महांश्च कीर्त्या। गायत्रोपासकस्य एतत् व्रतं भवति यत् महामनाः अक्षुद्रचित्तः स्यादित्यर्थः।
इति 11 खण्डभाष्यम्। 12 खण्डः अभिमन्थति स हिंकारो धूमो जायते स प्रस्तावो ज्वलति स उद्गीथोऽङ्गारा भवन्ति स प्रतिहार उपशान्यति तन्निधनं संशान्यति तन्निधनमेतद्रथन्तरमग्नौ प्रोतम्। अभिमन्थति स हिंकारः प्राथन्यात् अग्निर्धूमो जायते स प्रस्तावः अनन्तर्यात् ज्वलति स उद्गीथः हविसम्बन्धाच्छ्रैष्ठ्यं ज्वलनस्य अङ्गारा भवन्ति स प्रतिहारः अङ्गाराणां प्रतिहृतत्वात् उपशमः सावशेषत्वादग्नेः संशमः निःशेषोपशमः समाप्तिसामान्यान्निधनम्। एतद्रथन्तरम् अग्नौ प्रोतम्। मन्थने हि अग्निर्गीयते स य एवमेतद्रथन्तरमग्नौ प्रोतं वेद ब्रह्मवर्चस्यन्नादो भवति सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्या न प्रत्यग्निमाचामेन निष्ठीवेत्तद्व्रतम्। स य इत्यादि पूर्ववत् ब्रह्मवर्चसी वृत्तस्वाध्यायनिमित्तं तेजो ब्रह्मवर्चसम्। तेजस्तु केवलं त्विद्भावः अन्नादो दीप्ताग्निः न प्रत्यक् अग्निरभिमुखो न आचामेत् न भक्षयेत् किञ्चित् न निष्ठीवेत् श्लेष्मनिरसनं च न कुर्यात् तद्व्रतम्। इति 12 खण्डभाष्यम्। 13 खण्डः उपमन्त्रयते स हिंकारो ज्ञापयते स प्रस्तावः स्त्रिया सह शेते स उद्गीथः प्रतिस्त्रीं सह शेते स प्रतिहारः कालं गच्छति तन्निधनं पारं गच्छति तन्निधनमेतद्वामदेव्यम्। मिथुने प्रोतम्। उपमन्त्रयति संकेतं करोति। प्राथम्यात् स हिंकारः ज्ञापयते तोषयति स प्रस्तावः सह शयनम् एकपरिङ्कगमनम् स उद्गीथः श्रैष्ठ्यात् प्रतिस्त्रीं शयनं स्त्रिया अभिमुखीभावः स प्रतिहारः कालं गच्छति मैथुनेन पारं समाप्तिं गच्छति तन्निधनम्। एतद्वामदेव्यं मिथुने प्रोतम्। वायवम्बुमिथुनसम्बन्धात् स य एवमेतद्वामदेव्यं मिथुने प्रोतं वेद मिथुनी भवति मिथुनान्मिथुनात् प्रजायते सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्या न काञ्चन परिहरेत्तद्व्रतम्। स य इत्यादि पूर्ववत् मिथुनी भवति अविधुरो भवतीत्यर्थः। मिथुनान्मिथुनात् प्रजायते इति अमोघरेतस्त्वमुच्यते। न काञ्चन काञ्चिदपि स्त्रियं स्वात्मतल्पप्राप्तां न परिहरेत् समागमार्थिनीम्। वामदेव्यसामोपासनाङ्गत्वेन विधानात्। एतस्मादन्यत्र प्रतिषेधस्मृतयः वचनप्रामाण्याच्च धर्मावगतेर्न प्रतिषेधशास्त्रेणास्य विरोधः। इति 13 खण्डभाष्यम्। 14 खण्डः उद्यन्हिंकार उदितः प्रस्तावो मध्यन्दिन उद्गीथोपराह्णः प्रतिहारोस्तं यन्निधनमेतद्बृहदादित्ये प्रोतम्। उद्यन्सविता स हिंकारः प्राथन्याद्दर्शनस्य
उदितः प्रस्तावः प्रस्तवहेतुत्वात् कर्मणां मध्यन्दिना उद्गीतः श्रैष्ठ्यात् अपराह्णः प्रतिहारः पश्वादीनां गृहां प्रति हरणात् यदस्तं यंस्तन्निधनं रात्रौ गृहे निधानात् प्राणिनाम् एतद् बृहत् आदित्ये प्रोतं बृहतः आदित्यदैवत्यत्वात् स य एवमेतद्बृहदादित्ये प्रोतं वेद तेजस्व्यन्नादो भवति सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्या तपन्तं न निन्देत् तद्व्रतम् स य इत्यादि पूर्ववत् तपन्तं न निन्देत् तद्व्रतम् इति 14 15 खण्डः अभ्राणि सम्प्लवन्ते स हिंकारो मेघो जायते स प्रस्तावो वर्षति स उद्गीथो विद्योतते स्तनयति स प्रतिहार उद्गृह्णाति तन्निधनमेतद्वैरूपं पर्जन्ये प्रोतम् अभ्राणि अभरणात् मेघः उदकसेक्तृत्वात् उक्तार्थमन्यत् एतद्वैरूपं नाम साम पर्जन्ये प्रोतम् अनेकरूपत्वात् अभ्रादिभिः पर्जन्यस्य वैरूप्यं स य एवमेतद्वैरूपं पर्जन्ये प्रोतं वेद विरूपाश्च सुरूपाश्च पशूनवरुन्धे सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्या वर्षन्तं न निन्देत् तद्व्रतम् विरूपांश्च सुरूपांश्च जाविप्रभृतीन् पशूनवरुन्ध्ये प्राप्नोतीत्यर्थः वर्षन्तं न निन्देत् तद्व्रतम् इति 15 खण्डभाष्यम् 16 खण्डः वसन्तो हिंकारो ग्रीष्मः प्रस्तावो वर्षा उद्गीथः शरत्प्रतिहारो हेमन्तो निधनमेतद्वैराजमृतुषु प्रोतम् वसन्तो हिंकारः प्राथम्यात् ग्रीष्मः प्रस्तावः इत्यादि पूर्ववत् स य एवमेतद्वैराजमृतुषु प्रोतं वेद विराजति प्रजया पशुभिर्ब्रह्मवर्चसेन सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्यर्तु न निन्देत् तद्व्रतम् एतद्वैराजमृतुषु प्रोतं वेद विराजति ऋतुवत् यथा ऋतवः आर्तवैर्धर्मैर्विराजन्ते एवं प्रजादिभिर्विद्वानिति उक्तमन्यं ऋतु न निन्देत् तद्व्रतम् इति 16 खण्डभाष्यम् 17 खण्डः पृथिवी हिंकारोऽन्तरिक्षं प्रस्तावो द्यौरुद्गीथो दिशः प्रतिहारः समुद्रो निधनमेताः शक्वर्यो लोकेषु प्रोताः पृथिवी हिंकारा इत्यादि पूर्ववत् शक्वर्य इति नित्यं बहुवचनं रेवत्य इव लोकेषु प्रोताः स य एवमेताः शक्वर्यो लोकेषु प्रोता वेद लोकी भवति सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्या लोकान् न निन्देत् तद्व्रतम् लोकी भवति लोकफलेन युज्यत इत्यर्थः लोकान् न निन्देत् तद्व्रतम् इति 17 खण्डभाष्यम् 18 खण्डः अजा हिंकारोवयः प्रस्तावो गाव उद्गीथोऽश्वाः प्रतिहारः पुरुषो निधनमेता रेवत्यः पशुषु प्रोताः
अजा हिंकारा इत्यादि पूर्ववत् पशुषु प्रोताः स य एवमेता रेवत्यः पशुषु प्रोता वेद पशुमान् भवति सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्या पशु न निन्देत् तद्व्रतम् पशु न निन्देत् तद्व्रतम् इति 18 भाष्यम् 19 खण्डः लोमा हिंकारस्त्वक् प्रस्तावो मांसमुद्गीथोऽस्थि प्रतिहारो मज्जा निधनमेतद्यज्ञायज्ञीयं गेषु प्रोतम् लोमा हिंकारः देहावयवानां प्राथम्यात् त्वक् प्रस्तावः आनन्तर्यात् मांसम् उद्गीथः श्रैष्ठ्यात् अस्थि प्रतिहारः प्रतिहृतत्वात् मज्जा निधनम् आन्त्यात् एतद्यज्ञायज्ञीयं नाम साम देहावयवेषु प्रोतम् स य एवमेतद्यज्ञायज्ञीयं गेषु प्रोतं वेदाङ्गी भवति नाङ्गेन विहूर्च्छति सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्या संवत्सरं मज्नो नाश्नीयात् तद्व्रतं मज्नो नाश्नीयादिति वा अंगी भवति समग्रांगो भवतीत्यर्थः नांगेन हस्तपादादिना विहूर्च्छति न कुटिली भवति पंगुः कुणी वा इत्यर्थः संवत्सरं संवत्सरमात्रं मज्नो मांसानि नाश्नीयात् न भक्षयेत् बहुवचनं मत्स्योपलक्षणार्थम् मज्नो नाश्नीयात् सर्वदैव नाश्नीयादिति वा तद्व्रतम् इति 19 खण्डभाष्यम् 20 खण्डः अग्निर्हिंकारो वायुः प्रस्ताव आदित्य उद्गीथो नक्षत्राणि प्रतिहारश्चन्द्रमा निधनमेतद्राजनं देवतासु प्रोतम् अग्निः हिंकारः प्रथमस्थानत्वात् वायुः प्रस्तावः आनन्तर्यसामान्यात् आदित्यः उद्गीथः श्रैष्ठ्यात् नक्षत्राणि प्रतिहारः प्रतिहृतत्वात् चन्द्रमा निधनम् कर्मिणां तन्निधनात् एतद्राजनं देवतासु प्रोतम् देवतानां दीप्तिमत्वात् स य एवमेतद्राजनं देवतासु प्रोतं वेदैतासामेव देवताना सलोकता साष्टितां सायुज्यं गच्छति सर्वमायुरेति ज्योग्जीवति महां प्रजया पशुभिर्भवति महान् कीर्त्या ब्राह्मणान्ना निन्देत् तद्व्रतम् विद्वत्फलम् एतासामेवाज्ञादीनां देवतानां सलोकतां समानलोकतां सार्ष्टितां समानर्दित्वं सायुज्यं सयुग्भावम् एकदेहदेहित्वमित्येतत् वा शब्दोऽत्र लुप्तो द्रष्टव्यः सलोकतां वा इत्यादि भावनाविशेषतः फलविशेषोपपत्तेः गच्छति प्राप्नोति समुच्चयानुपपत्तेश्च ब्राह्मणा न निन्देत् तद्व्रतम् एते वै देवाः प्रत्यक्षं यद्ब्राह्मणाः इति श्रुतेः ब्राह्मणनिन्दा देवतानिन्दैवेति इति 20 खण्डभाष्यम् 21 खण्डः त्रयी विद्या हिंकारस्त्रय इमे लोकाः स प्रस्तावोऽग्निर्वायुरादित्यः स उद्गीथो नक्षत्राणि वयांसि मरीचयः स प्रतिहारः सर्पा गन्धर्वाः पितरस्तन्निधनमेतत्सामा
सर्वस्मिन् प्रोतम् त्रयी विद्या हिंकारः अज्ञादिसाम्ना अनन्तर्यं त्रयी विद्याया अज्ञादिकार्यत्वश्रुतेः हिंकारः प्रार्थन्यात् सर्वकर्तव्यानां त्रय इमे लोकास्तत्कार्यत्वादनन्तरा इति प्रस्तावः अज्ञादीनामुद्गीतत्वं श्रैष्ठ्यात् नक्षत्रादीनां प्रतिहृतत्वात् प्रतिहारत्वं सर्पादीनां धकारसामान्यान्निधनत्वम् एतत् साम नामविशेषाभावात् सामसमुदायः सामशब्दः सर्वस्मिन् प्रोतम् त्रयी विद्यादि हि सर्वम् त्रयी विद्यादिदृष्ट्या हिंकारादिसामभक्तय उपास्याः अतीतेष्वपि सामोपासनेषु येषु प्रोतं यद्यत् साम तद्दृष्ट्या तदुपास्यमिति कर्माङ्गानां दृष्टिविशेषेणेवाज्यस्य संस्कार्यत्वात् स य एवमेतत् साम सर्वस्मिन् प्रोतं वेद सर्वं ह भवति सर्वविषयसामविदः फलं सर्वं ह भवति सर्वेश्वरो भवतीत्यर्थः निरुपचरितसर्वभावे हि दिक्स्थेभ्यो बलिप्राप्त्यनुपपत्तिः तदेष श्लोको यानि पञ्चधा त्रीणि तेभ्यो न ज्यायः परमन्यदस्ति ततेतस्मिन्नर्थे एषः श्लोकः मन्त्रोऽप्यस्ति यानि पञ्चधा पञ्चप्रकारेण हिंकारादिविभागैः प्रोक्तानि त्रीणि त्रयी विद्यादीनि तेभ्यः पञ्चत्रिकेभ्यः ज्यायः महत्तरं परं च व्यतिरिक्तम् अन्यत् वस्त्वन्तरं नास्ति न विद्यत इत्यर्थः तत्रैव हि सर्वस्यान्तर्भावः यस्तद्वेद स वेद सर्वादिशो बलिमस्मै हरन्ति सर्वमस्मीत्युपासित तद्व्रतम् यः तत् यथोक्तं सर्वात्मकं साम वेद स वेद सर्वं स सर्वज्ञो भवतीत्यर्थः सर्वादिशः सर्वदिक्स्था अस्मै एवंविदे बलिं भोगं हरन्ति प्रापयन्तीत्यर्थः सर्वम् अस्मि भवामि इति एवम् एतत् साम उपासिता तस्य एतदेव व्रतम् द्विरुक्तिः सामोपासनसमाप्त्यर्थ इति 21खण्डभाष्यम् 22 खण्डः विनर्दि साम्नो वृणे पशव्यमित्यग्नेरुद्गीथो निरुक्तः प्रजापतेर्निरुक्तः सोमस्य मृदुश्लक्ष्णं वायोः श्लक्ष्णं बलवदिन्द्रस्य क्रौञ्चं बृहस्पतेरपध्वान्तं वरुणस्य तान् सर्वानेवोपसेवेत वारुणं त्वेव वर्जयेत् सामोपासनप्रसङ्गेन गानविशेषादिसम्पत् उद्गातुरुपदिश्यते फलविशेषसम्बन्धात् विनर्दि विशिष्टो नर्दः स्वरविशेषः ऋषभकुजितसमोऽस्तीति विनर्दि गानमिति वाक्यशेषः तच्च साम्नः सम्बन्धी पशुभ्यो हितं पशव्यम् अग्नेः अग्निदेवत्यं च उद्गीतः उद्गानम् तदहमेवं विशिष्टं वृणे प्रार्थये इति कश्चिद्यजमानः उद्गाता वा मन्यते अनिरुक्तः अमुकसमः इत्यविशेषितः प्रजापतेः प्रजापतिदेवत्यः स गानविशेषः अनिरुक्त्यात् प्रजापतेः निरुक्तः स्पष्टः सोमस्य सोमदेवत्यः स उद्गीत इत्यर्थः
मृदुश्लक्ष्णं च गानं वायोः वायुदेवत्यं तत् श्लक्ष्णं बलवच्च प्रयत्नाधिक्योपेतं च इन्द्रस्य ऐन्द्रं तद्गानम् क्रौञ्चं क्रौञ्च पक्षिनिनादसमं बृहस्पतेः बार्हस्पत्यं तत् अपध्वान्तं भिन्नकांस्य स्वरसमं वरुणस्य एतद्गानम् तान् सर्वानेवोपसेवेत प्रयुञ्जीत वारुणं त्वेवैकं वर्जयेत् अमृतत्वं देवेभ्य आगायानीत्यागायेत् स्वधां पितृभ्य आशां मनुष्येभ्यस्तृणोदकं पशुभ्यः स्वर्गं लोकं यजमानायान्नमात्मन आगायानीत्येतानि मनसा ध्यायन्न प्रमत्तः स्तुवीत अमृतत्वं देवेभ्य आगायानि साधयानि स्वधां पितृभ्य आगायानि आशां मनुष्येभ्यः आशां प्रार्थनां प्रार्थितमित्येतत् तृणोदकं पशुभ्यः स्वर्गं लोकं यजमानाय अन्नम् आत्मने मह्यम् आगायानि इत्येतानि मनसा चिन्तयन् ध्यायन् अप्रमत्तः स्वरोष्मव्यञ्जनादिभ्यः स्तुवीत सर्वे स्वरा इन्द्रस्यात्मानः सर्व ऊष्माणः प्रजापतेरात्मानः सर्वे स्पर्शा मृत्योरात्मानस्तं यदि स्वरेषु पालभेतेन्द्रं शरणं प्रपन्नो भुवं स त्वा प्रति वक्ष्यतीत्येनं ब्रूयात् सर्वे स्वरा अकारादय इन्द्रस्य बलकर्मणः प्राणस्य आत्मानः देहावयवस्थानीयाः सर्वे ऊष्माणः शशसहादयः प्रजापतेर्विराजः कश्यपस्य वा आत्मानः सर्वे स्पर्शाः कादयो व्यञ्जनानि मृत्योरात्मानः तमेवंविदमुद्गातारं यदि कश्चित् स्वरेषु पालभेत स्वरस्त्वया दुष्टः प्रयुक्त इति एवमुपालब्धः इन्द्रं प्राणमीश्वरं शरणम् आश्रयं प्रपन्नो भुवं स्वरां प्रयुञ्जानोऽहम् स इन्द्रः यत्तव वक्तव्यं त्वां प्रति वक्ष्यति स एव देव उत्तरं दास्यतीत्येनं ब्रूयात् अथ यद्येनमूष्मसु पालभेत प्रजापतिं शरणं प्रपन्नो भुवं स त्वा प्रतिपेक्ष्यतीत्येनं ब्रूयादथ यद्येनं स्पर्शेषु पालभेत मृत्युं शरणं प्रपन्नो भुवं स त्वा प्रतिधक्ष्यतीत्येनं ब्रूयात् अथ यद्येनमूष्मसु तथैवोपालभेत प्रजापतिं शरणं प्रपन्नो भुवं स त्वा प्रतिपेक्ष्यति सञ्चूर्णयिष्यतीत्येनं ब्रूयात् अथ यद्येनं स्पर्शेषु पालभेत मृत्युं शरणं प्रपन्नो भुवं स त्वा प्रतिधक्ष्यति भस्मीकरिष्यतीत्येनं ब्रूयात् सर्वे स्वरा घोषवन्तो बलवन्तो वक्तव्या इन्द्रे बलं ददानीति सर्व ऊष्माणोग्रस्ता अनिरस्ता विवृता वक्तव्याः प्रजापतेरात्मानं परिददानीति सर्वे स्पर्शालेशेनानभिनिहिता वक्तव्या मृत्योरात्मानं परिहराणीति यत इन्द्राद्यात्मानः स्वरादयः अतः सर्वे स्वराः घोषवन्तः बलवन्तो वक्तव्याः तथा अहमिन्द्रे बलं ददामि बलमादधानीति तथा सर्वे ऊष्माणः अग्रस्ताः अन्तरप्रवेशिताः अनिरस्ताः बहिरप्रक्षिप्ताः विवृताः विवृतप्रयत्नोपेताः
प्रजापतेरात्मानं परिददानि प्रयच्छानीति। सर्वे स्पर्शाः लेशेन शनकैः अनभिनिहिताः अनभिनिक्षिप्ता वक्तव्याः। मृत्योरात्मानं बालानिव शनकैः परिहरन् मृत्योरात्मानं परिहराणीति। इति 22खण्डभाष्यम्। त्रयोविंशः खण्डः त्रयो धर्मस्कन्धा यज्ञोऽध्ययनं दानमिति प्रथमस्तप एव द्वितीयो ब्रह्मचर्याचार्यकुलवासी तृतीयोऽत्यन्तमात्मानमाचार्यकुले वसादयन् सर्वा एते पुण्यलोका भवन्ति। ब्रह्मसंस्थोऽमृतत्वमेति। ओङ्कारस्योपासनविध्यर्थं त्रयो धर्मस्कन्धा इत्याद्यारभ्यते। नैवं मन्तव्यं सामावयवभूतस्यैवोद्गीतादिलक्षणस्योङ्कारस्योपासनात्फलं प्राप्यत इति। किं तर्हि यत्सर्वैरपि सामोपासनैः कर्मभिश्चाप्राप्यं तत्फलममृतत्वं केवलादोङ्कारोपासनात् प्राप्यत इति। तत्स्तुत्यर्थं सामप्रकरणे तदुपन्यासः। त्रयः त्रिसङ्ख्याका धर्मस्य स्कन्धाः धर्मस्कन्धाः धर्मप्रविभागा इत्यर्थः। के ते इति। आह यज्ञः अग्निहोत्रादिः। अध्ययनं सनियमस्य ऋगादेरभ्यासः। दानं बहिर्वेदी यथाशक्ति द्रव्यसंविभागो भिक्षमाणेभ्यः। इति एषः प्रथमः धर्मस्कन्धः गृहस्थसमवेतत्वात् तन्निर्वर्तकेन गृहस्थेन निर्दिश्यते। प्रथमः एक इत्यर्थः। द्वितीयतृतीयश्रवणात् न आद्यार्थः। तप एव द्वितीयः। तप इति कृच्छ्रचान्द्रायणादि तद्वान् तापसः परिव्राड्वा। न ब्रह्मसंस्थः आश्रमधर्ममात्रसंस्थः। ब्रह्मसंस्थस्य तु अमृतत्वश्रवणात्। द्वितीयः धर्मस्कन्धः। ब्रह्मचारी आचार्यकुले वस्तुं शीलमस्येत्याचार्यकुलवासी। अत्यन्तं यावज्जीवम् आत्मानं नियमैः आचार्यकुले अवसादयन् क्षपयन् देहं तृतीयः धर्मस्कन्धः। अत्यन्तमित्यादिविशेषणान्नैष्ठिक इति गम्यते। उपकुर्वाणस्य स्वाध्यायग्रहणार्थत्वात् न पुण्यलोकत्वं ब्रह्मचरेण। सर्व एते त्रयोऽप्याश्रमिणः यथोक्तैर्धर्मैः पुण्यलोका भवन्ति। पुण्यो लोको येषां त इमे पुण्यलोका आश्रमिणो भवन्ति। अवशिष्टस्त्वनुक्तः परिव्राट् तुरीयः ब्रह्मसंस्थाः ब्रह्मणि सम्यक् स्थितः। सोऽमृतत्वं पुण्यलोकविलक्षणममरणभावमात्यन्तिकम् इति। न आपेक्षिकम्। देवाद्यमृतत्ववत्। पुण्यलोकात् पृथक् अमृतत्वस्य विभागकरणात्। यदि च पुण्यलोकातिशयमात्रममृतत्वमभविष्यत् ततः पुण्यलोकत्वाद्विभक्तं नावक्ष्यत्। विभक्तोपदेशाच्च आत्यन्तिकममृतत्वमिति गम्यते। अत्र च आश्रमधर्मफलोपन्यासः प्रणवसेवास्तुत्यर्थः। न तत्फलविध्यर्थः। स्तुतये च प्रणवसेवायाः। आश्रमधर्मफलविधये च। इति हि भिद्येत वाक्यम्। तस्मात् स्मृतिप्रसिद्धाश्रमफलानुवादेन प्रणवसेवाफलममृतत्वं ब्रुवन् प्रणवसेवां स्तौति।
यथा पूर्णवर्मणः सेवा भक्तपरिधानमात्रफला राजवर्मणस्तु सेवा राज्यतुल्यफलेति तद्वत्। प्रणवश्च तत्सत्यं परं ब्रह्म तत्प्रतीकत्वात्। एतद्ध्येवाक्षरं ब्रह्म एतद्ध्येवाक्षरं परम् इत्याद्याम्नानात्काठके युक्तं तत्सेवातोऽमृतत्वम्। अत्र आहुः केचित् चतुर्नामाश्रमिणामविशेषेण स्वधर्मानुष्ठानात् पुण्यलोकता इहोक्ता ज्ञानवर्जितानां सर्व एते पुण्यलोका भवन्ति इति। नात्र परिव्राडवशेषितः परिव्राजकस्यापि ज्ञानं यमा नियमाश्च तप एवेति। तप एव द्वितीय इत्यत्र तपः शब्देन परिव्राट् तापसौ गृहीतौ। अतस्तेषामेव चतुर्णां यो ब्रह्मसंस्थः प्रणवसेवकः सोऽमृतत्वमेतीति चतुर्णामधिकृतत्वाविशेषात् ब्रह्मसंस्थत्वे प्रतिषेधाच्च स्वकर्मच्छिद्रे च ब्रह्मसंस्थतायां सामर्थ्योपपत्तेः। न च यववराहादिशब्दवत् ब्रह्मसंस्थशब्दः परिव्राजके रूढः ब्रह्मणि संस्थितिनिमित्तमुपादाय प्रवृत्तत्वात्। न हि रूढिशब्दा निमित्तमुपाददते सर्वेषां च ब्रह्मणि स्थितिरुपपद्यते यत्र यत्र निमित्तमस्ति ब्रह्मणि संस्थितिः। तस्य तस्य निमित्तवतो वाचकं सन्तं ब्रह्मसंस्थशब्दं परिव्राडेकविषये संकोचे कारणाभावात् निरोद्धुमयुक्तम्। न च पारिव्राज्याश्रमधर्ममात्रेणामृतत्वम् ज्ञानानर्थक्यप्रसङ्गात्। पारिव्राज्यधर्मयुक्तमेव ज्ञानममृतत्वसाधनमिति चेत् न आश्रमधर्मत्वाविशेषात्। धर्मो वा ज्ञानविशिष्टोऽमृतत्वसाधनमित्येतदपि सर्वाश्रमधर्माणामविशिष्टम्। न च वचनमस्ति परिव्राजकस्यैव ब्रह्मसंस्थस्य मोक्षः नान्येषाम् इति। ज्ञानान्मोक्ष इति च सर्वोपनिषदां सिद्धान्तः। तस्माद्य एव ब्रह्मसंस्थः स्वाश्रमविहितधर्मवतां सोऽमृतत्वमेतीति न कर्मनिमित्तविद्याप्रत्यययोर्विरोधात्। कर्त्राधिकारकक्रियाफलभेदप्रत्ययवत्त्वं हि निमित्तमुपादाय इदं कुरु इदं मा कार्षीः इति कर्मविधयः प्रवृत्ताः। तच्च निमित्तं न शास्त्रकृतं सर्वप्राणिषु दर्शनात्। सत् एकमेवाद्वितीयम् आत्मैवेदं सर्वं ब्रह्मैवेदं सर्वम् इति शास्त्रजन्यः प्रत्ययो विद्यारूपः स्वाभाविकं क्रियाकारकफलभेदप्रत्ययं कर्मविधिनिमित्तमनुपमृद्य न जायते भेदाभेदप्रत्यययोर्विरोधात्। न हि तैमिरिकद्विचन्द्रादिभेदप्रत्ययमनुपमृद्य तिमिरापगमे चन्द्रादेकत्वप्रत्यय उपजायते विद्याविद्याप्रत्यययोर्विरोधात्। तत्रैवं सति यं भेदप्रत्ययमुपादाय कर्मविधयः प्रवृत्ताः स यस्योपमर्दितः सत् एकमेवाद्वितीयं तत्सत्यं विकारभेदोऽनृतम् इत्येतद्वाक्यप्रमाणजनितेनैकत्वप्रत्ययेन स सर्वकर्मभ्यो निवृत्तः। निमित्तनिवृत्तेः
स च निवृत्तकर्मा ब्रह्म संस्था उच्यते। स च परिव्राडेव अन्यस्यासंभवात्। अन्यो हि अनिवृत्तभेदप्रत्ययः सोऽन्यत्पश्यन्शृण्वन्मन्वानो विजानन्निदं कृत्वेदं प्राप्नुयामीति हि मन्यते। तस्यैवं कुर्वतो न ब्रह्म संस्थता वाचारम्भणमात्रविकारानृताभिसन्धिप्रत्ययवत्वात्। न च असत्यमित्युपमर्दिते भेदप्रत्यये सत्यमिदमनेन कर्तव्यं मयेति प्रमाणप्रमेयबुद्धिरुपपद्यते। आकाश इव तलमलबुद्धिर्विवेकिनः उपमर्दितेऽपि भेदप्रत्यये कर्मभ्यो न निवर्तते चेत् प्रागिव भेदप्रत्ययानुपमर्दनादेकत्वप्रत्ययविधायकं वाक्यमप्रमाणीकृतं स्यात्। अभक्ष्यभक्षणादिप्रतिषेधवाक्यानां प्रामाण्यवत् युक्तमेकत्ववाक्यस्यापि प्रामाण्यं सर्वोपनिषदां तत्परत्वात्। कर्मविधीनामप्रामाण्यप्रसङ्गा इति चेत् न अनुपमर्दितभेदप्रत्ययवत्पुरुषविषये प्रामाण्योपपत्तेः स्वप्नादिप्रत्यय इव प्राक्प्रबोधात्। विवेकिनामकरणात् कर्मविधिप्रामाण्योच्छेद इति चेत् न काण्यविध्यनुच्छेददर्शनात्। न हि कामात्मता न प्रशस्तेत्येवं विज्ञानवद्भिः काण्यानि कर्माणि नानुष्ठीयन्त इति। काण्यकर्मविधय उच्छिद्यन्ते अनुष्ठीयन्त एव कामिभिरिति। तथा ब्रह्मसंस्थैर्ब्रह्मविद्भिर्नानुष्ठीयन्ते कर्माणीति न तद्विधय उच्छिद्यन्ते अब्रह्मविद्भिरनुष्ठीयन्त एवेति। परिव्राजकानां भिक्षाचरणादिवत् उत्पन्नैकत्वप्रत्ययानामपि गृहस्थादीनामग्निहोत्रादिकर्माणि वृत्तिरिति चेत् न प्रामाण्यचिन्तायां पुरुषप्रवृत्तेरदृष्टान्तत्वात् न हि नाभिचरेदिति प्रतिषिद्धमप्यभिचरणं कश्चित् कुर्वन् दृष्ट इति। शत्रौ द्वेषरहितेनापि विवेकिना अभिचरणं क्रियते। न च कर्मविधिप्रवृत्तिनिमित्ते भेदप्रत्यये बाधिते अग्निहोत्रादौ प्रवर्तकं निमित्तमस्ति। परिव्राजकस्यैव भिक्षाचरणादौ बुभुक्षादि प्रवर्तकम्। इहाप्यकरणे प्रत्यवायभयं प्रवर्तकमिति चेत् न भेदप्रत्ययवतोऽधिकृतत्वात्। भेदप्रत्ययवान् अनुपमर्दितभेदबुद्धिर्विद्यया यः स कर्मण्यधिकृत इत्यवोचाम। यो हि अधिकृतः कर्मणि तस्य तदकरणे प्रत्यवायः न निवृत्ताधिकारस्य गृहस्थस्यैव ब्रह्मचारिणो विशेषधर्माननुष्ठाने। एवं तर्हि सर्वः स्वाश्रमस्थः उत्पन्नैकत्वप्रत्ययः परिव्राडिति चेत् न स्वस्वामित्वभेदबुद्ध्यनिवृत्तेः कर्मार्थत्वाच्च इतराश्रमाणाम् अथ कर्म कुर्वीय इति श्रुतेः। तस्मात् स्वस्वामित्वाभावात् भिक्षुरेक एव परिव्राट्। न गृहस्थादिः एकत्वप्रत्ययविधिजनितेन प्रत्ययेन विधिनिमित्तभेदप्रत्ययस्योपमर्दितत्वात् यमनियमाद्यनुपपत्तिः परिव्राजकस्येति चेत् न बुभुक्षादिना एकत्वप्रत्ययात् प्रच्यावितस्योपपत्तेः
निवृत्त्यर्थत्वात् न च प्रतिषिद्धसेवा प्राप्तिः एकत्वप्रत्ययोत्पत्तेः प्रागेव प्रतिषिद्धत्वात् न हि रात्रौ कूपे कण्टके वा पतितः उदितेऽपि सवितरि पतति तस्मिन्नेव तस्मात् सिद्धं निवृत्तकर्म भिक्षुक एव ब्रह्मसंस्था इति यत्पुनरुक्तं सर्वेषां ज्ञानवर्जितानां पुण्यलोकतेति सत्यमेतत् यच्चोक्तं तपः शब्देन परिव्राडप्युक्ता इति एतदसत् कस्मात् परिव्राजकस्यैव निवृत्तभेदप्रत्ययस्य ब्रह्मसंस्थता सम्भवात् स एव हि अवशेषिता इत्यवोचाम एकत्वविज्ञानवतोऽग्निहोत्रादिवत्तपोनिवृत्तेश्च भेदबुद्धिमता एव हि तपः कर्तव्यता स्यात् एतेन कर्मच्छिद्रे ब्रह्मसंस्थता सामर्थ्यम् अप्रतिषेधश्च प्रत्युक्तः तथा ज्ञानवानेव निवृत्तकर्म परिव्राडिति ज्ञानवैयर्थ्यं प्रत्युक्तम् यत्पुनरुक्तं यववराहादिशब्दवत् परिव्राजके न रूढो ब्रह्मसंस्थशब्द इति तत्परिहृतम् तस्यैव ब्रह्मसंस्थता सम्भवान्नान्यस्येति यत्पुनरुक्तं रूढशब्दाः निमित्तं नोपाददत इति तन्न गृहस्थतक्षपरिव्राजकादिशब्ददर्शनात् गृहस्थितिपारिव्राज्यतक्षणादिनिमित्तोपादान अपि गृहस्थपरिव्राजकावाश्रमिविशेषे विशिष्टजातिमति च तक्षेति रूढा दृश्यन्ते शब्दाः न यत्र यत्र निमित्तानि तत्र तत्र वर्तन्ते प्रसिद्ध्यभावात् तथा इहापि ब्रह्मसंस्थशब्दो निवृत्तसर्वकर्म तत्साधनपरिव्राडेकविषयेत्याश्रमिणि परमहंसाख्ये वृत्त इह भवितुमर्हति मुख्यामृतत्वफलश्रवणात् अतश्चेदमेवैकं वेदोक्तं पारिव्राज्यम् न यज्ञोपवीतत्रिदण्डकमण्डलवादिपरिग्रह इति मुण्डोपरिग्रहोऽस्ङ्गः इति च श्रुतिः अत्याश्रमिभ्यः परमं पवित्रम् इत्यादि च श्वेताश्वतरीये निस्तुतिर्निर्नमस्कारः इत्यादि स्मृतिभ्यश्च तस्मात् कर्म न कुर्वन्ति यतयः पारदर्शिनः तस्मादलिङ्गो धर्मज्ञो व्यक्तलिङ्गः इत्यादि स्मृतिभ्यश्च यत्तु सांख्यैः कर्मत्यागोऽभ्युपगम्यते क्रियाकारकफलभेदबुद्धेः सत्यत्वाभ्युपगमात् तन्मृष्य यच्च बौद्धैः शून्यताभ्युपगमात् अकर्तृत्वमभ्युपगम्यते तदप्यसत् तदभ्युपगन्तुः सत्त्वाभ्युपगमात् यच्च अज्ञैरलसतया अकर्तृत्वाभ्युपगमः सोऽप्यसत् कारकबुद्धेरनिवर्तितत्वात् प्रमाणेन तस्मात् वेदान्तप्रमाणजनितैकत्वप्रत्ययवत एव कर्मनिवृत्तिलक्षणं पारिव्राज्यं ब्रह्मसंस्थत्वं चेति सिद्धम् एतेन गृहस्थस्यैकत्वविज्ञाने सति पारिव्राज्यमर्थसिद्धम् ननु अग्न्युत्सादनदोषभाक् स्यात् परिव्रजन् वीरः वा एष देवानां योग्रिमुद्वासयते इति श्रुतेः न दैवोत्सादितत्वात् उत्सन्न एव हि स एकत्वदर्शने जाते अपागादग्नेरग्नित्वं
इति श्रुतेः। अतो न दोषभाक् गृहस्थः परिव्रजन्निति यत्संस्थः अमृतत्वमेति। तन्निरूपणार्थमाह प्रजापतिर्लोकानभ्यतपत्तेभ्योऽभितप्तेभ्यस्त्रयी विद्या सम्प्रास्रवत्तामभ्यतपत्तस्य अभितप्ताया एतान्यक्षराणि सम्प्रास्रवन्त भूर्भुवः स्वरिति। प्रजापतिः विराट् कश्यपो वा लोकान् उद्दिश्य तेषु सारजिघृक्षया अभ्यतपत् अभितापं कृतवान् ध्यानं तपः कृतवानित्यर्थः। तेभ्यः अभितप्तेभ्यः सारभूता त्रयी विद्या सम्प्रास्रवत् प्रजापतेर्मनसि प्रत्यभादित्यर्थः। तामभ्यतपत् पूर्ववत् तस्य अभितप्तायाः एतान्यक्षराणि सम्प्रास्रवन्त भूर्भुवः स्वरिति व्याहृतयः। तान्यभ्यतपत्तेभ्योऽभितप्तेभ्य ओङ्कारः सम्प्रास्रवत्तद्यथा शङ्कुना सर्वाणि पर्णानि सन्तृण्णान्येवमोङ्कारेण सर्वा वाक्सन्तृण्णोङ्कार एवेदं सर्वमोङ्कार एवेदं सर्वम्। तानि अक्षराणि अभ्यतपत् तेभ्यः अभितप्तेभ्यः ओङ्कारः सम्प्रास्रवत् तत् ब्रह्म कीदृशमिति आह तद्यथा शङ्कुना पर्णनालेन सर्वाणि पर्णानि पत्रावयवजातानि सन्तृण्णानि निविद्धानि व्याप्तानीत्यर्थः। एवं ओङ्कारेण ब्रह्मणा परमात्मनः प्रतीकभूतेन सर्वा वाक्शब्दजातं सन्तृण्णा अकारो वै सर्वा वाक् इत्यादिश्रुतेः। परमात्मविकारश्च नामधेयमात्रम् इत्यतः ओङ्कार एवेदं सर्वमिति। द्विरभ्यासः आदरार्थः। लोकादिनिष्पादनकथनम् ओङ्कारस्तुत्यर्थमिति। इति त्रयोविंशखण्डभाष्यम्। चतुर्विंशः खण्डः सामोपासनप्रसङ्गेन कर्मगुणभूतत्वान्निवर्त्य ओङ्कारं परमात्मप्रतीकत्वादमृतत्वहेतुत्वेन महीकृत्य प्रकृतस्यैव यज्ञस्य अङ्गभूतानि सामहोममन्त्रोत्थानान्युपदिदिक्षन्नाः। ब्रह्मवादिनो वदन्ति यद्वसूनां प्रातः सवनरुद्राणां माध्यन्दिनसवनमादित्यानां च विश्वेषां च देवानां तृतीयसवनम्। ब्रह्मवादिनो वदन्ति यत्प्रातःसवनं प्रसिद्धं तद्वसूनाम् तैश्च प्रातःसवनसम्बद्धोऽयं लोको वशीकृतः प्रातःसवनेशानैः तथा हृदेर्माध्यन्दिनसवनेशानैः अन्तरिक्षलोकः आदित्यैश्च विश्वैर्देवैश्च तृतीयसवनेशानैस्तृतीयो लोको वशीकृतः इति यजमानस्य लोकोऽन्यः परिशिष्टो न विद्यते। क्व तर्हि यजमानस्य लोक इति स यस्तं न विद्यात् कथं कुर्यादथ विद्वान् कुर्यात्। अतः क्व तर्हि यजमानस्य लोकः यदर्थं यजते न क्वचिल्लोकोऽस्तीत्यभिप्रायः। लोकाय वै यजते यो यजते इति श्रुतेः। लोकाभावे च स यो यजमानः तं लोकस्वीकरणोपायं सामहोममन्त्रोत्थानलक्षणं न विद्यात् न विजानीयात्। सोऽन्यः कथं कुर्यात् यज्ञं न कथञ्चन तस्य कर्तृत्वमुपपद्यत इत्यर्थः।
सामादिविज्ञानस्तुतिपरत्वात् न अविदुषः कर्तृत्वं कर्ममात्रविदः प्रतिषिध्यते स्तुतये च सामादिविज्ञानस्य अविद्वत्कर्तृत्वप्रतिषेधाय च इति हि भिद्येत वाक्यम्। आद्ये च औषस्त्ये काण्डे अविदुषोऽपि कर्मास्तीति हेतुमवोचाम। अथ एतद्वक्ष्यमाणं सामाद्युपायं विद्वान् कुर्यात्। पुरा प्रातरनुवाकस्योपाकरणाज्घनेन गार्हपत्यस्योद्मुख उपविश्य स वासवं सामाभिगायति। किं तद्वेद्यमिति आह पुरा पूर्वं प्रातरनुवाकस्य शस्त्रस्य प्रारम्भात् जघनेन गार्हपत्यस्य पश्चादुन्मुखः सन् उपविश्य सः वासवं वसुदैवत्यं साम अभिगायति। लोकद्वारमपावार्णो पश्येम त्वा वयं राहुमाज्यायो इति। लोकद्वारम् अस्य पृथिवीलोकस्य प्राप्तये द्वारम् अपावृणु हि अग्ने तेन द्वारेण पश्येम त्वा त्वां राज्यायेति। अथ जुहोति नमोऽग्नये पृथिवीक्षिते लोकक्षिते लोकं मे यजमानाय विन्दैष वै यजमानस्य लोक एतास्मि। अथ अनन्तरं जुहोति अनेन मन्त्रेण नमोऽग्नये प्रह्वीभूताः तुभ्यं वयं पृथिवीक्षिते पृथिवीनिवासाय लोकक्षिते लोकनिवासाय पृथिवीलोकनिवासायेत्यर्थः। लोकं मे मह्यं यजमानाय विन्द लभस्व। एष वै मम यजमानस्य लोकः एता गन्ता अस्मि। अत्र यजमानः परस्तादायुषः स्वाहापजहि परिघमित्युक्तोत्तिष्ठति तस्मै वसवः प्रातः सवनं सम्प्रयच्छन्ति। अत्र अस्मिन् लोके यजमानः अहं आयुषः परस्तात् ऊर्ध्वं मृतः सन् इत्यर्थः। स्वाहेति जुहोति अपजहि अपनय परिघं लोकद्वारार्गलम् इति एतं मन्त्रम् उक्त्वा उत्तिष्ठति। एवमेतैर्वसुभ्यः प्रातः सवनसम्बद्धो लोको निष्क्रीतः स्यात्। ततस्ते प्रातः सवनं वसवो यजमानाय सम्प्रयच्छन्ति। पुरा माध्यन्दिनस्य सवनस्योपाकरणाज्घनेनाग्निध्रियस्योद्मुख उपविश्य सरौद्रं सामाभिगायति। लोकद्वरमपावार्णो पश्येम त्वा वयं वैराहुमाज्यायो इति। तथा अग्निध्रियस्य दक्षिणाग्नेः जघनेन उन्मुख उपविश्य सः रौद्रं साम अभिगायति यजमानः रुद्रदैवत्यं वैराज्याय। अथ जुहोति नमो वायवेऽन्तरिक्षक्षिते लोकक्षिते लोकं मे यजमानाय विन्दैष वै यजमानस्य लोक एतास्मि। अत्र यजमानः परस्तादायुषः स्वाहापजहि परिघमित्युक्तोत्तिष्ठति तस्मै रुद्रा माध्यन्दिनं सवनं सम्प्रयच्छन्ति। अन्तरिक्षक्षिता इत्यादि समानम्। पुरा तृतीयसवनस्योपाकरणाज्घनेनाहवनीयस्योद्मुख उपविश्य स आदित्यं स वैश्वदेवं सामाभिगायति। लोकद्वारमपावार्णो पश्येम त्वा वयं स्वाराहुमाज्यायो इति।
आदित्यमथ वैश्वदेवं लोकद्वारमपावार्नु पश्येम त्वा वयं साम्राहुमा ज्यायोव इति। तथा आहवनीयस्योन्मुख उपविश्य सः आदित्यदैवत्यम् आदित्यं वैश्वदेवं च साम अभिगायति क्रमेण स्वाराज्याय साम्राज्याय। अथ जुहोति नम आदित्येभ्यश्च विश्वेभ्यश्च देवेभ्यो दिवीक्षिद्भ्यो लोकक्षिद्भ्यो लोकं मे यजमानाय विन्दत। एष वै यजमानस्य लोक एतस्म्यत्र यजमानः परस्तादायुषः स्वाहा पहत परिघमित्युक्तोत्तिष्ठति। दिवीक्षिद्भ्य इत्येवमादि समानमन्यत्। विन्दत अपहत इति बहुवचनमात्रं विशेषः। याजमानं त्वेतत्। एतस्म्यत्र यजमान इत्यादिलिङ्गात्। तस्मा आदित्याश्च विश्वे च देवास्तृतीयसवनं सम्प्रयच्छन्त्येष ह वै यज्ञस्य मात्रां वेद य एवं वेद य एवं वेद। एष ह वै यजमानः एवंवित् यथोक्तस्य सामादेर्विद्वान् यज्ञस्य मात्रां यज्ञयाथात्म्यं वेद यथोक्तम्। य एवं वेदेति द्विरुक्तिरध्यायपरिसमाप्त्यर्थ। इति चतुर्विंशखण्डभाष्यम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ छान्दोग्योपनिषद्भाष्ये द्वितीयोऽध्यायः समाप्तः।